नैवेद्यं विश्लेष्य अनंतानंतदेवेश अनंतप्रदायक कृष्णार्पणमस्तु स्वस्तिर्पुण्यमानस्तु ओम श्री केशवाय स्वाहा केशवाय स्वाहा नारायणाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः विष्णुसूदनाय नमः उपेन्द्राय नमः हरे नमः ओम श्री कृष्णाय नमः ओम भूः ओम भुवः ओम स्वः ओम नमः ओम जनः ओम तपः सत्यम् आपोज्यो ओम यजमानेन पूर्वसंकृतप्रकारेण पूर्वाभाद्रानक्षत्रेण जातस्य दिवाकरनामधेयस्य तस्य कान्तायाः विशाखानक्षत्रे शिवराशो जातस्य सप्तानाम्याः कुमारस्य गणेशनः आरद्रानक्षत्रेण विराशो जातस्य उत्तरानक्षत्रे शिवराशो जातस्य गणेशनामधेयस्य सतविशानक्षत्रे विराशो जातस्य वैभवीनाम्याः अस्माकं कुले सकुटुम्बानां क्षेमस्थैर्यविजयवीर्यायुरारोग्यकृपाप्यर्थं सकलविघ्नदोषनिवारणार्थं महागणपते सहित क्षेत्रस्थानित्यपूर्णान्तरप्राप्त्यर्थं मध्यदिने भाद्रपदमासे पुण्यचतुर्थ्यायां काले महागणपते तथा वार्तीनागरालपुण्यान्तरप्राप्त्यर्थं मध्यदिने करिष्यमाणस्य गणपतिप्रीत्यर्थे माध्याह्निककाले करिष्यमाणस्य महापूजनसहित सन्ध्याकाले करिष्यमाणस्य हरिनामसङ्कीर्तनसहित रंगपूजा सेवाराधनस्य श्री महागणपति सहित
ವಾಲ್ಮೀನಾಗರಾಜ ವಿದ್ಯಂತೆ ಘನಾವಾರಣ ಸೌಲಭ್ಯ ಜನತೆಯಿಂದ ಪಂಚಾಮೃತ ಅಭಿಷೇಕ ಸಹಿತ ನಾಗದಮಿಕ ದೇವಾರಾಧನೆ उत्तम देहारोग्य प्राप्त विशेषतः नागरत्र सेवाराधना आचार्य मुखेन कारयिष्यते ಅದು ತುಳಸಿ ಎಲ್ಲ ಇಟ್ಕೊಂಡು ಬಾಯಿನಾಡನೆ
ವಿಶೇಷವಾಗಿ ಈ ಸಂವತ್ಸರದಲ್ಲಿ ಬೆಳೆದಂತಹ ಸಮಸ್ತ ಇದ್ದೇವೆ. ಧಾನ್ಯ ಸ್ವರೂಪಿಯಾದ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿ ದೇವಾಲಯದಿಂದ ಗೋವಿಂದ ಗೋವಿಂದ.